मित्रों नमस्कार। आज सोमवार है। भगवान शिव जी का श्री महाकाल कवचम का पाठ श्रवण करें। आपके संपूर्ण मनोरथ भगवान शाम्ब सदाशिव पूर्ण करेंगे। आइए पाठ शुरू करते हैं। श्री महाकाल कवचम। ओम श्री गणेशाय नमः। श्री भैरव उवाच अथ वक्ष्यामि देवेशि कवचम मंत्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरवैरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम्। अथ कवचम्। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते
यो ददाति सुशिष्येभ्यो वस्येतस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं। रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं। धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां। सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं। मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती। गुह्यातिगुह्यपरमं मूलविद्यामयं ध्रुवं। परमार्थप्रदं नित्यं भोगमोक्षैककारणं। महाभयहरं देवी महैश्वर्यप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरवैरितः। अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं। नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं। खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं। शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं। पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्येन सौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकं। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च। फलश्रुतिः
शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात्। मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्ध्योष्टौ करे तस्य महेश इव चापरः। रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत्। तस्मादेतत्सु कवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं। रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं। धनकामो लभेद् वित्तं पुत्रकामो लभेत् प्रजां। सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं। मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती। गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं। परमार्थप्रदं नित्यं भोगमोक्षैककारणं। महाभयहरं देवी महैश्वर्यप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरवैरितः। अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं। नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं। खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं। शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं। पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम्। अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्येन सौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु
देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यातिगुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरवैरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीङ्कारकं कण्ठदेशे
ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरवैरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं
पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम्। अथ कवचम्। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्येन सौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकं। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च। फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात्। मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्ध्योष्टौ करे तस्य महेश इव चापरः। रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत्। तस्मादेतत्सु कवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं। रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं। धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां। सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं। मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती। गुह्यातिगुह्यपरमं मूलविद्यामयं ध्रुवं। परमार्थप्रदं नित्यं भोगमोक्षैककारणं। महाभयहरं देवी महैश्वर्यप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरवैरितः।
अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम्। अथ कवचम्। ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्
ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरवैरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्बह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्याद् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा
कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं। धनकामो लभेद् वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती। गुह्यातिगुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरवैरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्येन सौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकं। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च। फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात्। मन्त्रेण म्रियते योगी
रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरवैरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम्। अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं
शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरवैरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् अथ कवचम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीङ्कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रीङ्कारं हृदयं पातु
ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। ॐ श्रीगणेशाय नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरवैरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः अथ ध्यानं श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्
एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। अथ कवचम्। ॐ ह्रं शिरः पातु मे कालः, ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं, मुखं ह्रीं बीजरूपिणी। ह्रीङ्कारकं कण्ठदेशे, ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ सव्येन सौ मम। ह्रीङ्कारं हृदयं पातु, ह्रं मे व्यादुदरं सदा। ह्रीं नाभिं पातु सततं देवी ह्रीङ्काररूपिणी। अव्यानमे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ, स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकं। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्यात्, दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च। फलश्रुतिः शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात्। मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्ध्योष्टौ करे तस्य महेश इव चापरः। रूपेण स्मरतुल्येष्टौ कामिनीनां प्रियो भवेत्। तस्मादेतत्सु कवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं। रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं। धनकामो लभेद्वित्तं, पुत्रकामो लभेत् प्रजां। सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे विश्वमङ्गलं नाम महाकालकवचं सम्पूर्णम्। प्रिय दर्शकों, इसी प्रकार के वीडियो देखने के लिए चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।